गोकर्ण उवाच त्वदर्थं तु गया पिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममश्चर्यमिदं महत् गयाश्रादानमुक्तिश्च मुक्तिश्चेदुपायो नापरस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम् Once more, मुक्तिश्चेदुपायो नापरस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरं प्रेत उवाच गयाश्राद्धशतेनापि मुक्तिर्मे न भविष्यति उपायमपरं कञ्चित्त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतश्रार्धनैर्मुक्ते चेदसाध्यं मोचनं तव इदानीं तु निजं स्थानं मातिष्ठ प्रेतनिर्भयः वन्मुक्तिसाधकं किञ्चिदाचरिष्ये विचार्य च धुन्धुकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न तदध्यगात् प्रातस्तमागतं दृष्ट्वा लोकप्रीत्या समागता तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिनैव ते पश्यन्त शास्त्रसञ्चयान् ततः सर्वे सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतः सूर्य स्फुटमित्यभ्यभाषत श्रीमद्भागवतान्मुक्ते सप्ताहं वाचनं कुरु इति सूर्यवच सर्वे धर्मरूपं तु विश्रुतां सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संशयनात्याय देशग्रामा ययुः पङ्वन्ध मन्दाश्च तेऽपि पापक्षयाय वै once more संश्रवणार्थाय देशग्रामजनाययो पङ्गुवन्धवृद्धमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदैवासनमास्ताय गोकर्णे कथयत्कथां स प्रेतोऽपि तथा यातः स्थानं पश्यन्नितस्ततः तप्तग्रन्थियुतं तत्र पश्यत्कीच कमुच्छ्रितं तन्मूलछिद्रमाविश्य श्रवणार्थं स्थितो यसौ वातरूपी स्थितं कर्तुम् अशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतरं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टमाख्यानं धेनुजोकरोत् दिनाते रक्षिता घाता तदा चित्रं बभूवः वंशैकग्रन्थिभेदो भूत् सशब्दं पश्यतां सतां द्वितीयेऽह्नि तथा सायं द्वितीयग्रन्थिभेदनं तृतीयेऽह्नि तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनैश्चैव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्द श्रवणोत्प्रेततां जहौ दिव्यरूपधरौ जातस्तुलसीदाममण्डितः पीतवासघनश्यामो मुकुटे कुण्डलान्वितः दिव्यरूपधरो जातस्तुलसीमा
तुलसीदाममण्डितः पीतवासो घनश्यामो मुकुटिकुण्डलान्वितः ननाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत् त्वयाहं मोचितो बन्धो कृपया प्रेतकश्मलात् धन्या भागवती वार्ता प्रेतपीडविनाशिनी सप्ताहोऽपि तथा धन्य कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्य कथा चेयं करिष्यति आर्द्रं शुष्कं लघुस्थूलं वाङ्मनकर्मभिकृतं श्रवणं विदहेत् पापं पावकसमिदो यथा अस्मिन् वै भारतवर्षे सूरिभिर्देव संसदि अकथाश्रावीणां पुंसां निष्फलं जन्म कीर्तितं किं मोहते रक्षितेन स्पुष्टेन बलीयसा अध्रुवेन शरीरेण शुष्कशास्त्रकथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितपैलेपितं चर्मावन्नद्धं दुर्गन्धं पात्रं मूत्रपुरीशयोः जराशोकविपाकार्तां रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं कुमिविड्भस्म संज्ञातं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कृतोऽयं साधयेनः यत् प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता सप्ताहश्रवणालोके प्राप्यते निकटे हरिः अतो दोषानिवृत्त्यर्थ नेतदेव हि साधनं बुद्बुधा इव तोयेषु मष्का इव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जितः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्त ग्रन्थिभेदकथाश्रवात् भिद्यते हृदयग्रन्थे छिद्यन्ते सर्वसंशयः क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दमालेप प्रक्षालनपटीयसि कथार्थिते स्थिते चित्ते मुक्तिरेव बुधैः स्मृता एवं ब्रुवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरदीप्तिमण्डलं सर्वेषां पश्यतां भेजे विमानं धुन्धुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः अनीतानि विमानानि न तेषां युगपत्कुल श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदकृतो जात प्रब्रुवन्तो हरिप्रियः हरिदास ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपौष्येव प्रयतेन श्रवणं कृतं मननादि तथा तेन स्थितश्चित्ते कृतं दृशम् अदृढं च हतं ज्ञानं प्रमोदेन हतं श्रुतं संदिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः वैष्णवो हतो देशो इतं श्राद्धमपात्रकं हतमश्रोत्रिये दानमनाचारं हतं कुलम् विश्वासो गुरुवाक्येषु स्वरिमन्दे नत्वभावना मनोदोषजयश्चैव कथयां निश्चला मतिः एवमधिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवम् गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनः श्रावणे मासि गोकर्ण कथामोचे तथा पुनः
रात्रवतीं भूय श्रवणं तैकृतं पुनः कथासमाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविबभूर्भुवः जय शब्द नमः शब्द तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरि गोकर्णं तु समालिङ्ग्य करोत्स्वसदृशं हरिः श्रोत्रो नयन् घनश्यामान् पीतकौशेयवाससः किरीटकुण्डलेनस्ता चक्रे हरिक्षणात् तत्ग्रामे मे स्थिता जीवा आश्वचाण्डालय जातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रोषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन च गोपाले गोलोकं गोपवल्लभं कथाश्रवणतः प्रीतो निर्ययो भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गता तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां च गणगते सदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात् भूमोत्र च ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्जीवत् कर्णेन गोकर्ण कथाक्षरो यैः पीतश्च ते गर्भगता न भूयः वन्स् मोर् फॉर क्लैरिटी भूमोत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितं कर्णेन गोकर्ण कथाक्षरो यै पीतश्च ये गर्भगता न भूय वादाम्बुपर्णाशन देहशोणैः स्तपोभिरुग्रैर्श्चिरकालसञ्चितैः योगैश संयान्ति न तां गतिं वै सप्ताहगाथा श्रवणेन यान्ति माम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थे ब्रह्मानन्दपरिप्लुतः आख्यानमेत मे तत्परं पवित्रं श्रुतं सकृद्दैर्विदहेत गौगं श्राद्धे प्रयुक्तं पितृतृप्तिमावहे नित्यं सुपाठाद पुनर्भवं च इति श्रीमद्पद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमहात्म्ये गोकर्णमोक्षवर्णनं नाम पञ्चोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।